जन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। वाल्मीकिगिरिसम्भूता रामसागरगामिनी पुनातु भुवनं पुण्या रामायण महानदी। अयि भोः रामायण महानद्यां तरितुम् इच्छुकाः हंसाः राजहंसाः भवद्भ्यः सर्वेभ्यः नमः। संस्कृत क्षेत्रे निरन्तरं विनूतनान् प्रयोगान् कुर्वती अग्रे सरन्ती संस्कृत भारती अस्मिन् वर्षे विनूतनाम् अन्याम् एकां योजनां चिन्तितवती अस्ति। तदेव गेहे गेहे रामायणम् इति। गेहे गेहे तन्नाम गृहे गृहे प्रतिगृहं रामायणम्। गेहे गेहे रामायणम् इति अस्याः योजनायाः नाम। किमर्थम् एषा योजना इदानीं स्वीकृता अस्ति इति चेत् काचित् पृष्ठभूमिका अस्ति। वयं सर्वेपि जानीमः एव, सर्वेषाम् अस्माकम् आदर्शपुरुषः भगवान् श्रीरामचन्द्रः अस्ति। तस्य जन्मस्थानम् इति अस्माभिः यत् विश्वस्यते, तस्याम् अयोध्यायां भगवतः श्रीरामस्य किञ्चन मन्दिरं निर्मातव्यम् इति दीर्घकालात् योजना प्रवर्तमाना एव आसीत्। तो मध्ये बहवः प्रत्यूहाः विघ्नाः आगताः। अन्ततो गत्वा सर्वेषां विघ्नानाम् अपसारणस्य अनन्तरम् इदानीं मन्दिरनिर्माणम् अवश्यमेव करिष्यते निर्णयोऽपि जातः अस्ति। मूलशिला संस्थापनमपि तत्र सञ्जातमस्ति। मन्दिरस्य निर्माणम् आरब्धमपि अस्ति। अग्रिमेषु 2-3 वर्षेषु अत्यन्तं भव्यं राममन्दिरं तत्र निर्मितं भविष्यति। अस्मिन् स्ववसरे वयं सर्वेपि स्वकीयं योगदानं कथं कर्तुं शक्नुमः? प्रायः वयं सर्वेपि अस्माकं शक्त्यनुसारं धनसमर्पणमपि तत्र कृतवन्तः स्याम एव। तदस्त्येव तेन सह विशिष्य तन्वा मनसा च अस्माभिः किञ्चित् कार्यं करणीयं, येन मन्दिरनिर्माणस्य पृष्ठपोषणशक्तिः प्रवृद्धा भवेत् इति कल्पना मनसि निधाय तस्मिन्नेव अवसरे श्रीमद् रामायणं गृहं गृहं प्रति प्रापणीयम्, गेहं गेहं प्रति रामायणस्य प्रापणं करणीयम् इति धिया एषा योजना कल्पिता।
श्रीमद् रामायणं भगवता महर्षिणा वाल्मीकिना विरचितम् अस्ति। रामायणस्य कथा अस्माभिः सर्वैः श्रुतपूर्वा एव, किन्तु मूलं वाल्मीकि रामायणं यदस्ति प्रायः अस्मासु बहुभिः तस्य अध्ययनं कृतं न भवति। यद्यपि वयं संस्कृतज्ञाः स्मः, संस्कृतज्ञैरपि अस्माभिः सकृदपि आन्तं वाल्मीकि रामायणं प्रायः पठितं न भवति। केचन एव पठितवन्तः स्युः। भवन्तः पृच्छन्तु संस्कृतज्ञान्, आन्तं वाल्मीकि रामायणं पठितमस्ति किम् इति प्रश्नं पृच्छन्तु। प्रायः बहूनां मुखात् उत्तरं भवति, केचन सर्गाः पठिताः। आन्तं वाल्मीकि रामायणं पूर्णं पठितं न भवति। अहं चिन्तयामि पूर्णस्य वाल्मीकि रामायणस्य आन्तं पठनं पारायणं सकृदपि वा करणीयं। संस्कृतज्ञानां तु अस्माकम् अवश्यम् एतदेकम् उत्तरदायित्वं भवति। संस्कृतज्ञः सन्नपि अहं वाल्मीकि रामायणं सकृदपि आन्तं न पठितवान् इति चेत् निश्चयेन मया लज्जा अनुभोक्तव्या भवति। पठनं तु करणीयं, मनसि विचारः आगच्छति मयापि अध्ययनं करणीयम् इति, किन्तु तदर्थं किञ्चन निमित्तम् अपेक्षितं भवति। अस्मिन् अवसरे करणीयमेव, तादृशं किञ्चन निमित्तम् अपेक्षितं भवति, यस्मिन् सति वयं तादृशं कार्यम् अवश्यमेव कुर्मः। अतः एव सम्पूर्णस्य वाल्मीकि रामायणस्य अध्ययनं कर्तुम् एकम् उत्तमं निमित्तं कल्पयितुमेव संस्कृतभारत्या एषा योजना स्वीकृता अस्ति। अग्रिम रामनवमीतः आरभ्य प्रायः वर्षं यावत् वयं निरन्तरं प्रतिदिनमपि श्रीमद् रामायणस्य पारायणं कुर्वन्तः भवामः चेत् वर्षाभ्यन्तरे संपूर्णं वाल्मीकि रामायणं समापयितुं शक्नुयाम। तथा करणीयं येन राम मंदिरं यत् निर्मीयमाणमस्ति तस्य पृष्ठतः काचित् शक्तिः, नैतिकी शक्तिः सिद्धा भविष्यति इति मनसि निधाय तदर्थं संस्कृतभारत्या एषा योजना समुपकल्पिता अस्ति। पुनः पारंपरिकदृष्ट्या यदि चिन्तनं क्रियते, वाल्मीकि रामायणस्य पारायणं क्रियते चेत् कियान् लाभः भवति, जन्म सार्थक्यं सिद्ध्यति। कश्चन श्लोकः अस्ति, वेदवेद्ये पर्रे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षात् रामायणात्मना इति। परः पुमान्, परमः पुरुषः भगवान् श्रीमन्नारायणः श्रीरामचन्द्रः, सः एव वेदवेद्यः, वेदैः वेत्तुं योग्यः वेदवेद्यः परमः पुरुषः अस्ति सः श्रीमन्नारायणः। सः एव दशरथस्य आत्मज रूपेण जन्म प्राप्तवान्।
वेद वेद्यः सः अस्ति, सः तत्र जन्म प्राप्तवान्, तदा वेदः कुत्र गतः इति प्रश्नः क्रियते चेत् वेदः साक्षात् प्राचेतसात् रामायणात्मना अगच्छत्। प्राचेतसः वाल्मीकि महर्षिः यः अस्ति तस्य मुखात् वेदः एव रामायण रूपेण प्रावर्तत। अतः वेदः एव रामायणं, रामायणमेव वेदः। अस्माकं परम्परायां कदाचित् सर्वेषां वेदपारायणस्य अधिकारः न स्यात्। तादृशैः किं कर्तव्यं? तैरपि निराशैः न भवितव्यं। श्रीमद्रामायणं पठ्यताम्। श्रीमद्रामायणं वेदात् न भिन्नम्। वेदः एव रामायणरूपेण परिणतम् अभवत्। अतः श्रीमद्रामायणस्य पारायणेन वेदपारायणस्य यत् पुण्यं तदेव पुण्यं लभ्यते इति पारंपरिकी काचित् दृष्टिः। अन्यापि दृष्टिः अस्ति। चरितं रघुनाथस्य शतकोटि प्रविस्तरम् एकैकम् अक्षरं प्रोक्तं महापातकनाशनम्। श्रीमद्रामायणस्य एकैकः श्लोकः, श्लोकस्य एकः पादः, पादे विद्यमानम् एकैकम् अक्षरमपि महापातकं विनाशयति इति अस्माकं परंपरा विश्वसिति। यदि वयम् अत्र विश्वासं कुर्मः इतोपि सन्तोषः, पुण्यप्राप्तिः भविष्यति, वेदपारायणस्य पुण्यं लभ्यते, महापातकनाशनं भविष्यति, एतदस्ति इति चिन्तयामश्चेदपि अत्यन्तं सन्तोषः एव। तथैव अन्या या दृष्टिः अस्ति, राममन्दिरनिर्माणस्य पृष्ठतः नैतिकशक्त्याः सम्पादनम् इदं तु अवश्यमेव सिद्ध्यति। तथैव समग्रदेशे रामायणविषये या श्रद्धा अस्ति तस्याः श्रद्धायाः कारणतः संघटनशक्तिः अपि वर्धते इति सर्वं मनसि निधाय संस्कृतभारत्या एषा गेहे गेहे रामायणम् इति योजना स्वीकृता अस्ति। मध्ये कदाचित् केचन प्रश्नाः अस्माकं मनसि उत्पन्नाः भवेयुः। यथा रामायणं पठनीयं, रामायणस्य कथा ज्ञातव्या, तत्र कस्यापि विप्रतिपत्तिः नास्ति। वाल्मीकि रामायणमेव पठनीयम् इति कुतः? अस्माकं स्वीयासु भाषासु रामायणानि सन्ति एव। संस्कृत भाषायामपि भिन्न भिन्न रामायणानि सन्ति एव। अतः एतावत् बृहद्गात्रकं 24,000 श्लोकान्वितं वाल्मीकि रामायणमेव कुतः? अन्यत् किञ्चित् संक्षिप्तं रामायणं कुतः न इति कश्चन प्रश्नः भवितुमर्हति। सरलम् उत्तरं तु वयं जानीमः एव। अन्यत् यत्किमपि रामायणम् अनन्तरकाले आगतं भवतु नाम, तो सर्वस्यापि मूलमस्ति श्रीमद्वाल्मीकि रामायणमेव। लोके छन्दोबद्धैः लौकिक छन्दोभिः उपनिबद्धैः श्लोकैः उपेतं प्रथमं काव्यम् आदि काव्यम् इति वाल्मीकि रामायणस्यैव प्रतीतिः अस्ति। मूलं किमिति चेत् वाल्मीकि रामायणमेव। अतः अस्माभिः मूलं प्रत्येव गन्तव्यम्। यथा गंगा नदी
हिमालये प्रभवति, सर्वत्र प्रवहति सा, हिमालयात् प्रभवति सर्वत्र प्रवहति सा, काश्यामपि अस्ति, प्रयागेपि अस्ति, अन्यत्र कुत्रापि अस्ति। सर्वत्र स्नानकरणेन सन्तोषः यद्यपि लभ्यते, तथापि साक्षात् यत्र प्रभवति गंगोत्रीमेव गत्वा गोमुखे तत्र स्नानं क्रियते चेत् यावान् आनन्दः लभ्यते न तावान् अन्यत्र करणेन। एवमेव सतीष्वपि अन्यासु कथासु मूलं रामायणं किमस्ति कथमस्ति तत्र एव गत्वा सकृत् अवगाहनं करणीयमिति सर्वस्यापि मनसि इच्छा भवत्येव। तस्मात् कारणात् अस्माभिः सकृत् मूल रामायणम् अवश्यं पठनीयमेव। तदर्थम् एषा योजना स्वीकृता अस्ति। इदञ्च कार्यं सर्वैरपि आसक्तैः अस्माभिः कर्तुं योग्यम्। निरन्तरम् एतत् कार्यं करणीयम्। इदं तु व्रतबुद्ध्या अस्माभिः करणीयमस्ति। गृहे वयं कदाचित् कानिचित् व्रतानि आचरेम। व्रतम् आचरति इत्युक्ते सः अत्यन्तं श्रद्धया व्रतम् आचरति। तथैव अस्माभिः अत्यन्तं श्रद्धया इदं कार्यं करणीयमस्ति। इदञ्च निरन्तरं करणीयमस्ति। व्रतानि यदा आचरामः कञ्चित् कालं करोमि, मध्ये कञ्चित् कालं न करोमि इति प्रायः न क्रियते। मध्ये विश्रान्तिः न स्वीक्रियते। नैरन्तर्यम् अपेक्षितं भवति। एवम् इदं व्रतम् अस्माभिः स्वीकृतं चेत् निरन्तरम् इदं व्रतम् अस्माभिः अनुष्ठेयं भवति। एतावतः महतः काव्यस्य व्रतरूपेण निरन्तरं पठनं कतिचन जनाः अङ्गीकुर्युः वा इति अस्माकं मनसि कश्चन प्रश्नः आसीत्। किन्तु आश्चर्यस्य विषयः नाम सहस्राधिकाः जनाः अहमहमिकया आगत्य स्वस्य नाम पञ्जीकरणं कृतवन्तः। अहमपि पारायणं करिष्यामि, अहमपि पारायणं करिष्यामि। अतः इदानीं वयं प्रायः परसहस्राः जनाः इदं रामायण पारायण रूपं यज्ञम् आचरन्तः स्मः। तत्र निरन्तरं करणीयम् इति संकल्पः अस्ति। रामायणे आहत्य उत्तरकाण्डमपि योजयित्वा 48,600 सर्गाः सन्ति। यदि वयं प्रतिदिनं सर्गद्वयं पठेम नियतरूपेण तदा 24,300 दिनेषु पूर्णं रामायणं समापयितुं शक्नुमः। यद्यपि वर्षे इतोपि कानिचित् दिनानि भवन्ति, कदाचित् गृहे जाताशौचं मृताशौचम् इत्यादिकं भवितुमर्हति। तादृशानि दिनानि परित्यज्य वयं पठामः चेत् आहत्य एकस्मिन् वर्षे वर्षाभ्यन्तरे सम्पूर्णं वाल्मीकिरामायणं पठितुं शक्नुमः। 24,000 श्लोकान् अपि पठितुं शक्नुमः वर्षाभ्यन्तरे। अतः तथैव करणीया इति अस्माभिः योजना कल्पिता अस्ति। तत्सम्बन्धे द्वित्राः सूचनाः सन्ति। निश्चयेन एतद् कार्यं श्रद्धया प्रत्येकेन जनेन अपि कर्तुं शक्यते। स्त्री अपि कर्तुं शक्नोति, पुरुषोऽपि कर्तुं शक्नोति, बालः अपि
यः सम्यक् संस्कृतं पठितुं शक्नोति सोऽपि कर्तुं शक्नोति। जाति इत्यादि कोऽपि भेदः अत्र नास्ति। श्रद्धालुः सर्वोऽपि इदं कार्यं कर्तुं शक्नोति, स्वगृहे एव उपविश्य कर्तुं शक्नोति। स्वस्य गृहस्य या परंपरा अस्ति, वयं देवम् इति यं भावयामः तस्य पुरतः उपविश्य दीपं ज्वालयित्वा रामायण पुस्तकं संस्थाप्य पुस्तकस्य नमस्कारं कृत्वा वयं साक्षात् रामायणस्य पारायणस्य आरम्भं कर्तुं शक्नुमः। अयमेव आचारः, एवमेव करणीयम् इति तथा किमपि नास्ति। रामायण पारायणार्थं यत्किमपि पुस्तकं स्वीक्रियतां नाम, विशिष्य गीता प्रेस् पुस्तकानि अत्यन्तं प्रसिद्धानि भवन्ति, तानि पुस्तकानि स्वीकृत्य पारायणं कुर्मः चेत् उत्तमम्। तस्य अनुवादसहितानि पुस्तकानि राज्ये राज्ये लभ्येरन् तानि अपि स्वीकर्तुं शक्नुयुः। तस्मिन् पुस्तके विशेषतया पारायणात् आरम्भे मङ्गलाचरणं कृतं भवति। आदिमङ्गलम् मङ्गलाचरणरूपेण केचन श्लोकाः भवन्ति। तान् श्लोकान् पठित्वा अनन्तरं सर्गद्वयं पठित्वा तदनन्तरम् अन्ते अन्त्यमङ्गलरूपेण केचन श्लोकाः भवन्ति। भवन्तः तद् पुस्तकं स्वीकृत्य परिशीलयन्ति चेत् ज्ञातुं शक्नुवन्ति मङ्गलश्लोकाः के। तान् श्लोकान् पठित्वा पूर्वमपि श्लोकाः अनन्तरमपि श्लोकाः तथा पठनं कृत्वा अनन्तरं मध्ये सर्गद्वयस्य पारायणं कर्तव्यम्। केचन प्रश्नं पृच्छेयुः, किं तद् मङ्गलं करणीयमेव वा इति। तत्रापि अस्माकं परम्परा एवं विश्वसिति। यत्किञ्चित् क्रियते चेत् काव्यस्य अध्ययनम् इत्यादिकम् आदौ मङ्गलाचरणं कर्तव्यम्, अन्तेपि मङ्गलाचरणं कर्तव्यम्, निर्विघ्न परिसमाप्ति निमित्तम् इति नैयायिकाः मन्यन्ते। अस्तु नाम एषः अस्माकं विश्वासः अस्ति, एषा परम्परा अस्ति। अतः परम्परानुरोधेन आदिमङ्गलं कृत्वा सर्गद्वयस्य पारायणं कृत्वा अन्त्यमङ्गलं च पठित्वा वयं तस्य दिनस्य रामायणपारायणं समापयामः। प्रातः भवितुमर्हति, सायं भवितुमर्हति, यदा कदा प्रातः वा सायं वा शुद्धाः सन्तः स्नानादिकं कृत्वा रामायणस्य पारायणं वयं करिष्यामः। मध्ये कदाचित् आशौचादिकम् आपतितं चेत् तानि दिनानि परित्यज्य पुनः अनुवर्तनं कर्तुं शक्नुमः एव। एतेन क्रमेण निरन्तरं वयं प्रतिदिनं सर्गद्वयमिव पारायणं कुर्मः। मध्ये एकः प्रश्नः भवति, अस्माभिः यत् क्रियमाणमस्ति इदमस्ति श्रीमद्वाल्मीकिरामायणस्य पारायणं। पारायणमस्ति, वयम् एतदेव पारायणं यदि इच्छेम अध्ययनरूपेण परिवर्तयितुमपि शक्नुमः। पारायणम् अध्ययनम् इति शब्दद्वयमस्ति। द्वयोर्मध्ये कः भेदः इति पृच्छ्यते चेत् सामान्यतः पारायणं यदा क्रियते तद् प्रायशः शब्दप्रधानं भवति। शब्दानां स्पष्टम् उच्चारणं तत्रैव तात्पर्यं भवति, तदेव अत्यन्तं मुख्यमपि, तत्र संशयः नास्ति। निर्दुष्टं पठनं वाचनं पारायणं। विष्णुसहस्रनाम स्तोत्रमस्ति, तादृशस्तोत्राणां पारायणं वयं कुर्मः, समीचीनमेव। किन्तु तस्मिन् पारायणे प्रायः अर्थादिविषये अधिकं चिन्तनं न क्रियते। न करणीयमिति किमपि नास्ति प्रायः, किन्तु वयम् एतदेव अध्ययनरूपेणापि चिन्तयामः चेत् पारायणं कुर्वन्तः एव वयं
अध्ययनदृष्ट्या अपि चिन्तयामः चेत् इतोपि अधिकं लाभान्विताः भवितुं शक्नुयामः। तर्हि अध्ययनदृष्टिः नाम का इति चेत् मध्ये मध्ये अर्थानुसन्धानपुरस्सरं यदि पठेम, तर्हि अस्मासु बहवः एतावता सामान्यं संस्कृतं जानीयाम एव। रामायणस्य भाषा एतावती सरला अस्ति, प्रायः सामान्यं संस्कृतं यः जानाति सोऽपि तत्र तत्र अर्थम् अवगन्तुं शक्नुयात्। कुत्रचित् क्लेशः भवेत्, तादृशप्रसङ्गं विना अन्यत्र सर्वत्रापि सः अर्थम् अवगन्तुं शक्नोति एव। अतः यदा पारायणं कुर्वन्तः भवामः तस्मिन्नेव अवसरे अर्थानुसन्धानमपि कुर्वन्तः यदि गच्छेम तद् पारायणम् अध्ययनं भवति। सरला भाषा अस्ति, भाषामपि परिशीलयितुं शक्नुमः। वाल्मीकिमहर्षेः भाषाप्रयोगः नितरां सरलः भवति, तथैव नितराम् आकर्षकः भवति। एकमेव शब्दं सः तत्र तत्र पुनः पुनः प्रयुङ्क्ते। वयं पुनः पुनः रामायणं परिशीलयामः चेत् केषु शब्देषु वाल्मीकिमहर्षेः अत्यन्तं प्रीतिः इति अवगन्तुं शक्नुमः। सीतायाः विषये स अनेकेषु स्थानेषु सीतासुरसुतोपमा इति शब्दस्य प्रयोगं करोति। अहं चिन्तयामि तस्मिन् शब्दे तस्य महती प्रीतिः। रामस्य विषये वक्तव्यं चेत् कौसल्यानन्दवर्धनः इति वदति। लक्ष्मणस्य विषये वक्तव्यं चेत् सुमित्रानन्दवर्धनः इति वदति। भरतस्य विषये स्थानद्वये कैकेय्यानन्दवर्धनः इति शब्दस्य प्रयोगं कृतवान् अस्ति। एवं विशिष्टानां शब्दानां प्रयोगं वाल्मीकिः करोति, तदपि वयं ज्ञातुं शक्नुमः। पुनः व्याकरणादिषु केषाञ्चित् आसक्तिः अस्ति तच्चेत् तादृशान् प्रयोगान् अपि वयं तत्र तत्र द्रष्टुं शक्नुमः, सङ्ग्रहीतुं शक्नुमः। यदि तादृशी दृष्टिः अस्माकम् अस्ति तर्हि अपि अध्ययनकर्तृषु एकं निवेदनम्। अध्ययनं यदा कुर्मः तदा हस्ते काञ्चित् लेखनीं वा अङ्कनीं वा गृहीत्वा उपविशामः चेत् कश्चन विशिष्टः प्रयोगः तत्र दृष्टः, सुन्दरः शब्दः प्राप्तः, तथा अस्ति चेत् तत्र अधोरेखाङ्कनं कुर्मः चेत् अनन्तरं तस्य परिशीलनं कर्तुं शक्नुमः। अतः भाषाभ्यासदृष्ट्यापि महते लाभाय कल्पते श्रीमद्रामायणस्य पारायणमस्ति। अतः अन्ते इदमेव निवेदनं करोमि अहम्। अस्माभिः एकं निमित्तं स्वीकृत्य अस्मिन् अवसरे श्रीमद्रामायणस्य पारायणं करणीयम् इति कश्चन सङ्कल्पः कृतः अस्ति। वयं कृतसङ्कल्पाः स्मः। समाप्तिपर्यन्तमपि वयं एतद् कार्यं न त्यजेम। रामनवमीतः आरभ्य निरन्तरं वर्षं यावत् वयं प्रतिदिनं रामायणस्य सर्गद्वयं पठन्तः एव भवेम। यावत् रामायणस्य समाप्तिः तावत्पर्यन्तमपि निरन्तरम् अस्माकं पठनं भविष्यति। एवं निर्णयं कुर्मः। वयं पञ्जीकरणं कृतवन्तः स्मः। कियन्तः जनाः पठन्ति? देशस्य विविधेषु कोणेषु वर्तमानाः जनाः सर्वेपि एतत् कार्यं कुर्वन्तः सन्ति। एतेन अस्माकं कियान् आनन्दः भवति। यदि एतादृशः प्रयत्नः कृतः न भविष्यत् निश्चयेनापि एतावन्तः जनाः युगपत् श्रीमद्रामायणस्य पठनस्य आरम्भं न अकरिष्यन्। केनचित् कारणेन रामायणस्य एतादृशं पठनं कर्तुम् अस्माभिः सर्वैः कश्चन अवसरः प्राप्तः अस्ति।
वयम् एतस्य सदुपयोगं कुर्वन्तः रामायणस्य पठनं पारायणम् अध्ययनं च आवर्षं करिष्यामः। भगवतः श्रीरामस्य कृपापात्राणि भवेम। एतावदेव निवेद्य विरमामि। नमो नमः।